आरम्भं कुर्मः। रामो राजमणिः सदा विजयते, रामं रमेशं भजे। रामेणाभिहता निशाचरचमूः, रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं, रामस्य दासोऽस्म्यहम्। रामे चित्तलयः सदा भवतु मे, भो राम मामुद्धर। प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये, ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं, देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। Namaste सर्वेभ्यः. Welcome to one and all for today's chanting session. Let's start with the shloka number 10. गन्धिमती भगिनी, हलो हाँ। गान्धिमती ज्येष्ठादशे भगिनी गान्धिमती गन्धिमती भगिनी यस यस योष्टादश दशन जपे नित्यम। योष्टादशन जपे नित्यम. Actually, it is dasham. Makara will go and chachajajani. That is yoštadasham jape nityam. Yoštadasham jape nityam. Naro nischala manasaha. Coming to the second line, third pada. Jnana siddhim salabhate. Jnana siddhim, dhim is mahaprana. Salabhate, labhate, bha is mahaprana. Tato yati param, param padam. Tato yati param padam. Again I repeat. Yoštadasham jape nityam. Naro nischalam manasaha. Jnana siddhim salabhate. Tato yati param padam. Let us start. Okay. Yoštadasha. Sorry. Are you there, Bhagini? yes Bhagini. Yoštadasham jape nityam. योष्ठादशं जपे नित्यं. Jabe no jape. योष्ठादश जपे नित्यं. योष्टादशं जपे नित्यं. योष्ठादशे योष्टादशं योष्टा योष्ठा योष्ठा दशं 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 योष्टादशं योष्ठादशं जपे नित्यं. जपे नित्यं. योष्टादशं जपे नित्यं. योष्टादशें जपे नित्यं. जपे नित्यं. Finish. जपे नरो निश्चल मानसः. नरो निश्चल मानसः. नरो निश्चल मानसः. ज्ञानसिद्धिं सलभते. ज्ञानसिद्धिं सलभते. ज्ञानसिद्धिं सलभते. ततो याति परं पदम्. ततो याति परं पदम्. ततो याति परं पदम्. Yeah, उत्तमं भगिनी. Practice. Okay, thank you. वसंतराजा भगिनी, योष्टादशं जपे नित्यम्. योष्टादशं जपे नित्यम्. योष्टादशं जपे नित्यम्. नरो निश्चलमानसः. नरो निश्चलमानसः. नरो निश्चलमानसः. ज्ञानसिद्धिं सलभते. ज्ञानसिद्धिं सलभते. ज्ञानसिद्धिं सलभते. ततो याति परं पदम्.
ततो याति परं पदम् ततो याति परं Yadi is पदम् not there. Tato yati. ततो याति परं पदम् ततो याति परं पदम् Uttamam Bhagini. Sujata Sridhar Bhagini. Yes, sir. योष्टादशं जपे नित्यं मनरो निश्चलमानसः योऽष्टादशं जपे नित्यं नरो निश्चलमानसः योऽष्टादशं जपे नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं स लभते ततो याति परं पदम् ज्ञानसिद्धिं स लभते ततो याति परं पदम् ज्ञानसिद्धिं स लभते ततो याति परं पदम् उत्तमं भगिनि Thank you, ma'am. Nalini Bhagini. Namaste, ma'am. योष्टादशं जपे नित्यं नरो निश्चलमानसः योऽष्टादशं जपे नित्यं नरो निश्चलमानसः योऽष्टादशं जपे नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं स लभते ततो याति परं पदम् ज्ञानसिद्धिं स लभते ततो याति परं पदम् ज्ञानसिद्धिं स लभते ततो याति परं पदम् उत्तमं भगिनि उत्तमम् Prema Kotishwaran Bhagini. Yes, Mahodaya. योष्टादशं जपे नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं स लभते ततो याति परं पदम् योष्टादशं जपे नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं स लभते ततो याति परं पदम् उत्तमं भगिनि Now this they have given the gist. Anyone who recites the 18 chapters of Bhagavad Gita every day with a pure and unshaken mind attains perfection in knowledge and reaches the highest state in life and supreme goal. But in this modern era, nobody has the time. But still, you try at least one chapter in a day, like that, 18 days. So whoever recites, they can try 18 chapters too. Dr. Subramanian Mahodaya. हाँ महोदय Full shloka Mahodaya. योष्टादशं जपे नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं स लभते ततो याति परं पदम् Uttama Mahodaya. Let's move on to the next one, shloka number 11. Mekhala Prakash Bhagini. Yes, Mahodaya. Pathe, the is Mahaprana. Pathe samagre. Samagre, gre is dirgha. Sampurne. Pate samagre sampurne. Tatordham pata macharet. Tatordham. Dham is Mahaprana. Patha again. Mahaprana tha. Macharet. Tata godanajam punyam. Tada godanajam punyam labhate natra samshayaha. Labhate bha is Mahaprana. Natra samshayaha. Let us start again. Pathe samagre sampurne. पाठे समग्रे सम्पूर्णे पाठे समग्रे सम्पूर्णे Tatordham patamacharet. तथोर्थं पाठमाचरेत् तथोर्थं पाठमाचरेत् Tada godanajam punyam. तथा गोदानजं पुण्यं तथा गोदानजं पुण्यं Tada तथा tadha तथा
तदा ओके तथा ओके तथा गोदानजं पुण्यं लभते नात्र संशयः लभते नात्र संशयः लभते नात्र संशयः उत्तमं भगिनि कृष्णा पवनी भगिनी पाठे समग्रे सम्पूर्णे पाठे समग्रे सम्पूर्णे पाठे समग्रे सम्पूर्णे ततोर्धं पाठमाचरेत् ततोर्धं पाठमाचरेत् ततोर्धं पाठमाचरेत् ततोर्धं पाठमाचरेत् उत्तमं तदा गोदानजं पुण्यं तदा गोदानजं पुण्यं तदा गोदानजं पुण्यं लभते नात्र संशयः लभते नात्र संशयः लभते नात्र संशयः उत्तमं भगिनि विनीता जयकुमार भगिनी पाठे समग्रे सम्पूर्णे ततोर्धं पाठमाचरेत् पाठे समग्रे सम्पूर्णे ततोर्धं पाठमाचरेत् पाठे समग्रे सम्पूर्णे ततोर्धं पाठमाचरेत् माचरेत् also should be held पाठमाचरेत् तदा गोदानजं पुण्यं लभते नात्र संशयः तदा गोदानजं पुण्यं लभते नात्र संशयः तदा गोदानजं पुण्यं लभते नात्र संशयः उत्तमं भगिनि विमला भगिनी यस् महोदय पाठे समग्रे सम्पूर्णे ततोर्धं पाठमाचरेत् पाठे समग्रे सम्पूर्णे ततोर्थं पाठमाचरेत् पाठे समग्रे सम्पूर्णे ततोर्थं पाठमाचरेत् तदा गोदानजं पुण्यं लभते नात्र संशयः तदा गोदानजं पुण्यं लभते नात्र संशयः तदा गोदानजं पुण्यं लभते नात्र संशयः उत्तमं भगिनि धन्यवादः विजयलक्ष्मी भगिनी यस् महोदय पाठे समग्रे सम्पूर्णे ततोर्धं पाठमाचरेत् तदा गोदानजं पुण्यं लभते नात्र संशयः पाठे समग्रे सम्पूर्णे ततोर्धं पाठमाचरेत् तदा गोदानजं पुण्यं लभते नात्र संशयः उत्तमं भगिनि पाठमाचरेत् that also should be held okay उत्तमं if complete reading of 18 chapters is not possible then even if only half is read he attains the benefit of giving a cow as a gift there is no doubt about it if cannot be possible if it is not possible for you to recite or do the parayanam of 18 chapters half if you read half that is 9 chapters is equal to gifting the cow that's all coming to the गणेश प्रसाद महोदय full shloka mahodaya yes sir पाठे समग्रे सम्पूर्णे ततोर्धं पाठमाचरेत्
तदा गोदानजं पुण्यं लभते नात्र संशयः. Uttama Mahodaya. Let's move on to the next one. Shloka number 12. Thank you, madam. निर्मला नटराजन भगिनी. नमस्ते महोदय. त्रिभागं पठमानस्तु. त्रिभागं भा is महाप्राण, patha tha is महाप्राण. त्रिभागं पठमानस्तु गंगा स्नान फलं लभेत. गंगा स्नान फलं is there makara, next letter is la. गंगा स्नान फलल लभेत, not falal, falal labhet. Phe is again Mahaprana, Pha is also Mahaprana. Shadamsham japamanastu. Shadamsham Makara Timutu. Next letter is Ja, Cha Cha Ja Janya. Shadamsham japamanastu. Somayagha phalam labhet. Again the La is there. To remove the Makara, Somayagha phalal labhet. Labhet, Bhe is Mahaprana, Pha is Mahaprana. Let us start beginning. त्रिभागं पठमानस्तु. त्रिभागं पठमानस्तु. त्रिभागं पठमानस्तु. गंगा स्नान फलं लभेत. गंगा स्नान फलं लभेत. गंगा स्नान फलं लभेत. षडंशं जपमानस्तु. षडंशं जपमानस्तु. षडंशं जपमानस्तु. सोमयागफलं लभेत. सोमयागफलं लभेत. सोमयागफलं लभेत. उत्तमं भगिनि. धन्यवादः. राजन नारायणन महोदय. हाँ महोदय. त्रिभागं पठमानस्तु. त्रिभागं पठमानस्तु. त्रिभागं पठमानस्तु. गंगा स्नान फलं लभेत. गंगा स्नान फलं लभेत. गंगा स्नान फलं लभेत. षडंशं जपमानस्तु. षडप्सं जपमानस्तु. षडप्सं जपमानस्तु. सोमयागफलं लभेत. सोमयागफलं लभेत. सोमयागफलं लभेत. उत्तमं महोदय. थैंक यू महोदय. नीरजा भगिनी. त्रिभागं पठमानस्तु. गंगा स्नान फलं लभेत. त्रिभागं पठमानस्तु. गंगा स्नान फलं लभेत. त्रिभागं पठमानस्तु. गंगा स्नान फलं लभेत. षडंशं जपमानस्तु. सोमयागफलं लभेत. षडंशं जपमानस्तु. सोमयागफलं लभेत. षडंशं जपमानस्तु. सोमयागफलं लभेत. उत्तमं भगिनि. रमादेवी भगिनी. यस महोदय. त्रिभागं पठमानस्तु. गंगा स्नान फलं लभेत. त्रिभागं पठमानस्तु. गंगा स्नान फलं लभेत. त्रिभागं पठमानस्तु. गंगा स्नान फलं लभेत. षडंशं जपमानस्तु. सोमयागफलं लभेत. षडंशं जपमानस्तु. सोमयागफलं लभेत. उत्तमं भगिनि. षडंशं जपमानस्तु. सोमयागफलं लभेत. उत्तमं भगिनि. रम्या भगिनी. यस भगिनी. त्रिभागं पठमानस्तु. गंगा स्नान फलं लभेत.
षडंशं जपमानस्तु सोमयागफलं लभेत् त्रिभागं पठमानस्तु गङ्गास्नानफलं लभेत् षडंशं जपमानस्तु सोमयागफलं लभेत् उत्तमं भगिनी. He who recites 6 chapters of the Bhagavad Gita, he achieves the merit of a bath in the sacred river of Ganga, Gangastana. And who recites 3 chapters at least of the Bhagavad Gita, the person will attain the merit of performing a Soma Yaga, which is a kind of ritual. So, three bhaga means 3, that is 3. 3 chapters if you attain, if you perform, if you read, then you will get the punya of doing that Soma Yaga. That's all he says. We'll move on to Anya Nagaraj Bhagini. Full shloka Bhagini. Full shloka Bhagini. Bhagini. त्रिभागं पठमानस्तु गङ्गास्नानफलं लभेत् षडंशं जपमानस्तु सोमयागफलं लभेत्. Uttama Bhagini. Let's move on to the next one, shloka number 13. Sundari Bhagini. Namaste Mahoday. Namaste. Ekadhyayam tu yo nityam. Ekadhyayam tu. Remove the makara. Next letter is la. Tatadadana. So ekadhyayam tu yo nityam. Ekadhyayam tu yo nityam. Dhya is Mahaprana. Pathate bhakti sanyutaha. Pathate, not samyutaha. Sanyutaha. Pathate, tha is Mahaprana. Pathate bhakti, bha is Mahaprana. Sanyutaha. Coming to the second line, third pada. Rudralokamavapnoti. Atnoti. Rudralokamavapnoti. Gano bhutva vase chiram. Chi, just press it. There are 2 chis. Gano bhutva. Bhu is Mahaprana. Vase chiram. Vase chiram. Let us start beginning. Ekadhyayantu yo nityam. Ekadhyayantu yo nityam. Ekadhyayantu yo nityam. Pathate bhakti sanyutaha. Patate bhakti sanyutaha. Patate bhakti sanyutaha. Rudralokamavapnoti. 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 Gano bhutva vase chiram. Gano bhutva vase chiram. Gano bhutva vase chiram. Uttamam Bhagini. Veena Panishri Bhagini. Veena Bhagini. Veena Bhagini. Savitri Ramesh Bhagini. Yes, sir. Ekadhyayantu yo nityam. Ekadhyayantu yo nityam. Ekadhyayantu yo nityam. Pathate bhakti sanyutaha. Pathate bhakti sanyutaha. Pathate bhakti sanyutaha. Rudralokamavapnoti. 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 Not bhuti. Not Rudralokamavapnoti. Rudralokamavapnoti. Gano bhutva vase chiram. Gano bhutva vase chiram. Gano bhutva vase chiram. Uttamam Bhagini. Thank you, ma'am. Savitri Gopalan Bhagini. Savitri Gopalan Bhagini. Rajeshwari Prasanna Bhagini. Namaste Bhajan. Ekadhyayantu yo nityam. Pathate bhakti sanyutaha. Ekadhyayantu yo nityam.
पठते भक्तिसंयुतः एकाध्यायन्तु यो नित्यं पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वसेच्छिरम् रुद्रलोकमवाप्नोति गणो भूत्वा वसेच्छिरम् रुद्रलोकमवाप्नोति गणो भूत्वा वसेच्छिरम् उत्तमं भगिनि शोभा एरिस्वामी भगिनी यस् महोदय एकाध्यायन्तु यो नित्यं पठते भक्तिसंयुतः एकाध्यायन्तु यो नित्यं पठते भक्तिसंयुतः संयुतः एकाध्यायन्तु यो नाना I have already explained भगिनी okay एकाध्यायन्तु यो नित्यं पठते भक्तिसंयुतः पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वसेच्छिरम् रुद्रलोकम् अवाप्नोति गणो भूत्वा वसेश्चिरम् रुद्रलोकम् अवाप्नोति गणो भूत्वा वसेश्चिरम् जी सावित्री भगिनी सावित्री गोपालन भगिनी थैंक यू मैडम यत् महोदय एकाध्यायन्तु यो नित्यं पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वसेच्छिरम् एकाध्यायन्तु यो नित्यं पठते भक्तिसंयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वसेच्छिरम् उत्तमं भगिनी The person who reads one chapter of Bhagavad Gita every day with supreme faith and devotion attains to the world of Rudra, that is Shivaloka, and will become a Rudra Gana, an attendant to Lord Shiva. Lives there for many years. I repeat again, if you cannot read 18 chapters, at least read half of it. If half is not possible, at least read 6 of it or 3. Otherwise, at least one chapter of Bhagavad Gita every day with supreme faith and devotion, the person will attain, that is Shivaloka, Rudraloka, and he will become a Rudragana and lives there for many years. Kritika Vijay Bhagini. Namaste Bhagini. Full shloka Bhagini. Ekadhyayantu yo nityam pathate bhakti sanyutah रुद्रलोकमवाप्नोति गणो भूत्वा वसेच्चिरम्. Uttamam Bhagini. Let's move on to the next one. Shloka number 14. Usha Chandar Bhagini. Mहोदय. Adhyayam shloka padam va. Adhyayam makara only. Adhyayam. Dhya is Mahaprana. Shloka padam. To remove the makara, next letter is va. So whenever ya, va, la comes, we have to use the same thing. Shloka padam va. Va is dirgha. Nityam yaha patathe naraha. To remove the makara from nityam, next letter is ya. So nityaya. Nityayaha. Here to remove the visarga, next letter again is, after visarga is pa. Nityayah patate naraha. Nityayah patate naraha. Tha is Mahaprana. Coming to second line, third pada. Sayati naratam yavat. Sayati naratam. To remove the makara from naratam, next letter is ya. Sayati naratam yavat. Sayati naratam yavat. Manvantaram vasundhare. Manvantaram. To remove the makara, next letter is va. Manvantaram vasundhare. Manvantaram vasundhare. Please note that if you have some corrections, kindly do it. Yavat manvantaram. Let us start beginning.
अध्यायं श्लोकपादौ वा अध्यायं श्लोकपादौ वा अध्यायं श्लोकपादौ वा नित्यं यः पठते नरः नित्यं यः पठते नरः नित्यं यः पठते नरः स याति नरकां यावत् स याति नरकां यावत् स याति नरकां यावत् मन्वन्तरं वसुन्धरे मन्वन्तरौ वसुन्धरे मन्वन्तरौ वसुन्धरे। उत्तमं भगिनि। धन्यवादः। मेनका शरवणन् भगिनी। अध्यायं श्लोकपादौ वा अध्यायं श्लोकपादौ वा अध्यायं श्लोकपादौ वा नित्यं यः पठते नरः नित्यं यः पठते नरः यौ पठते यौ is not there यः पठते नरः यः पठते नरः यः पठते नरः स याति नरकां यावत् स याति नरकां यावत् स याति नरकां यावत् मन्वन्तरं वसुन्धरे मन्वन्तरं वसुन्धरे मन्वन्तरं वसुन्धरे। उत्तमं भगिनि। लक्ष्मी भगिनी। यस् महोदय। अध्यायं श्लोकपादौ वा नित्यं यः पठते नरः अध्यायं श्लोकपादौ वा नित्यं यः पठते नरः अध्यायं श्लोकपादौ वा नित्यं यः पठते नरः स याति नरकां यावत् मन्वन्तरं वसुन्धरे यावत्ता मैम அது யாவன் போட்டிருக்கு யாவத்தா यावत् ओके स याति नरकां यावत् मन्वन्तरं वसुन्धरे मन्वन्तरं वसुन्धरे स याति नरकां यावन् यावत् ओके स याति नरकां यावत् मन्वन्तरौ वसुन्धरे स याति नरकां यावत् मन्वन्तरौ वसुन्धरे। उत्तमं भगिनि। धन्यवादः। नीरजा भगिनी। अध्यायं श्लोकपादौ वा नित्यं यः पठते नरः अध्यायं श्लोकपादं वा नित्यं यः पठते नरः। Bagini, I have already explained about the Anunasika rule. Adhyayam shloka padau va nityam yah pathate naraha. Sorry, madam. No problem. अध्यायं श्लोकपादौ वा नित्यं यः पठते नरः। अध्यायं श्लोकपादौ वा नित्यं यः पठते नरः। स याति नरकां यावत् मन्वन्तरं वसुन्धरे स याति नरकां यावत् मन्वन्तरं वसुन्धरे। Manvantaram Vasundhare. I know that you don't have the PDF. When you get the printouts, you please do note down the corrections of Anunasika.
मन्वन्तरं वसुन्धरे स याति नरतां यावत् मन्वन्तरं वसुन्धरे स याति नरतां यावत् मन्वन्तरं वसुन्धरे उत्तमं भगिनि हेमावती पी भगिनी आं महोदय अध्यायं श्लोकपादं वा नित्यं यः पठते नरः स याति नरतां यावत् मन्वन्तरं वसुन्धरे अध्यायं श्लोकपादं वा नित्यं यः पठते नरः स याति नरतां यावत् मन्वन्तरं वसुन्धरे उत्तमं भगिनि now they have said, they said, oh Prithvi, if one reads even a part of the chapter daily, first he asked us to recite all the 18, then 9, then 6, then 3 and 1. Now at least a part of the chapter he retains a human body till the end of Manvantara, that is 71 Mahayugas. And you know the years, how many years they have given. So that means if you recite few shlokas from the chapter every day, you will get the human body till the end of Manvantara. Advaita Mahodaya. Advaita Mahodaya. Rajini Subramaniam Bhagini. Yes, Full Mahodaya. shloka Bhagini. Yes. अध्यायं श्लोकपादं वा नित्यं पठते नरः स याति नरकां यावत् मन्वन्तरं वसुन्धरे. Uttamam Bhagini. Let's move on to the next one. Shloka number 15. धन्यवाद. 15. Hemalata Bhagini. Yes, Bhagini. Gitayaha shloka dashakam. Gitayaha. To remove the visarga, next letter is Sha. Gitayash shloka dashakam. Gitaya, all are dirgha. Gitaya shloka dashakam. Sapta pancha chatushtayam. Sapta pancha chatushtayam. Coming to second line, third pada. Dvau trinekam tadardham va. Dvau trinekam. Ma kara, to remove the ma kara, next letter is the ta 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 dana. Dvau trinekan tadardham. That again to remove the ma kara, va is there. Tadardham va. Again I repeat. Dvau trinekan tadardham va. Shlokanam yah pate naraha. Shlokanai. To remove the ma kara, next letter is ya. Shlokanai. Yaha is there. To remove the visarga, next letter is pa. Yah paten naraha. The is Mahaprana. Let us start Bhagini. Gitaya shloka dashakam. Gitaya shokadashakam. Gitaya shokadashakam. Shloka dashakam. Shloka. Shlokadashakam. Gitaya shlokadashakam. Sapta pancha chatushtayam. Sapta pancha chatushtayam. Sapta pancha chatushtayam. Dvau trinekam tadardham va. Dvau trinekam tadardham va. Dvau trinekam tadardham. You should pronounce dvau. Dvau, okay. Dvau trinekam tadardham va. Dvau trinekam tadardham va. Shlokanayah paten naraha. Shlokanayah pate naraha. Shlokanayah pate naraha. Uttamam. Vasanta Palani Swami Bhagini. Yazimi. Vasanta Palani Swami Bhagini.
गन्धिमती भगिनी यस् महोदय गीताया श्लोकदशकम् गीताया श्लोकदशकम् गीताया श्लोकदशकम् सप्तपञ्चचतुष्टयम् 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 चतु you don't say chatu सप्तपञ्चचतुष्टयम् द्वौ त्रीनेकं तदर्धौ वा धौत्रीनेकं तदर्धौ वा धौत्रीनेकं तदाधौ वा तदर्धौ वा धौत्रीनेकं तदर्धौ वा श्लोकानायः पठेन्नरः श्लोकानायः पठे नरः श्लोकानायः पठे नरः उत्तमं भगिनि सुजाता श्रीधर भगिनी सुजाता श्रीधर भगिनी राजेश्वरी प्रसन्ना भगिनी गीताया श्लोकदशकं सप्तपञ्चचतुष्टयम् गीताया श्लोकदशकम् सप्तपञ्चचतुष्टयम् गीताया श्लोकदशकम् सप्तपञ्चचतुष्टयम् द्वौ त्रीनेकं तदर्धौ वा श्लोकानायः पठेन्नरः द्वौ त्रीनेकं तदर्थौ वा श्लोकानाय पठे नरः द्वौ त्रीनेकं तदर्थौ वा श्लोकानाय पठे नरः उत्तमं भगिनि वसंतराजा भगिनी गीताया श्लोकदशकं सप्तपञ्चचतुष्टयम् गीताया श्लोकदशकम् सप्तपञ्चचतुष्टयम् गीताया श्लोकदशकम् सप्तपञ्चचतुष्टयम् द्वौ त्रीनेकं तदर्धौ वा श्लोकानयः पठेन्नरः द्वौ त्रीनेकं तदर्थौ वा श्लोकानायः पठेन्नरः द्वौ त्रीनेकं तदर्थौ वा श्लोकानायः पठेन्नरः उत्तमं भगिनि अद्वैत महोदय यस् महोदय गीताया श्लोकदशकं सप्तपञ्चचतुष्टयम् द्वौ त्रीनेकं तदर्धौ वा श्लोकानायः पठेन्नरः गीताया श्लोकदशकम् सप्तपञ्चचतुष्टयम् सप्तपञ्चचतुष्टयम् द्वौ त्रीनेकं तदर्थौ वा श्लोकानायः पठेन्नरः उत्तमम् he who repeats 10, 7, 5, 4, 3 or 2 shlokas or even one or half of it attains the region of the moon and lives there for 10,000 years. Accustomed to the daily study of Bhagavad Gita, a dying man comes back to life again as a human being in a good family. So that means we have to keep on reading the Bhagavad Gita. उषा भगिनी हाँ जी फुल श्लोक भगिनी या श्लोकदशकं सप्तपञ्चचतुष्टयम् पञ्च सप्तपञ्चचतुष्टयम् द्वौ त्रीनेकं
ददौ वा श्लोकानायः पठेन्नरः Uttamam Bhagini. Now recite that shloka number 10. We'll do the revision. Usha Bhagini. योष्टादशं जपे नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं स लभते ततो याति परं पदम् Uttamam Usha Bhagini. गणेश प्रसाद महोदय. Yes, sir. पाठे समग्रे संपूर्णे ततोर्धं पाठमाचरेत् तदा गोदानजं पुण्यं लभते नात्र संशयः. Uttamam Mahodaya. प्रेमा कोटीश्वरन भगिनी. Yes, Mahodaya. त्रिभागं पठमानस्तु गंगा स्नान फलल्लभेत् षडं जपमानस्तु सोमयाग फलल्लभेत्. Uttamam Bhagini. धन्यवाद. सुकन्या नागराज भगिनी. हाँ महोदय. एकाध्यायन्तु यो नित्यं पठते भक्ति संयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वसेत्थिरम्. Uttamam Bhagini. रजनी सुब्रमण्यम भगिनी. Yes, Mahodaya. 14, no? Yes. अध्यायं श्लोकपादौ वा नित्यं यः पठते नरः सयाति नरताय यावत् मन्वन्तरौ वसुन्धरे. Uttamam Bhagini. Uttamam. धन्यवाद. रम्या भगिनी. गीताया श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौ त्रीनेकं तदर्थं वा श्लोकानायः पठेन्नरः. Uttamam Bhagini. योष्टादशं जपे नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं स लभते ततो याति परं पदम्. पाठे समग्रे संपूर्णे ततोर्धं पाठमाचरेत् तदा गोदानजं पुण्यं लभते नात्र संशयः. त्रिभागं पठमानस्तु गंगा स्नान फलल्लभेत् षडं जपमानस्तु सोमयाग फलल्लभेत्. एकाध्यायन्तु यो नित्यं पठते भक्ति संयुतः रुद्रलोकमवाप्नोति गणो भूत्वा वसेच्चिरम्. अध्यायं श्लोकपादं वा नित्यं यः पठते नरः स याति नरतां यावत् मन्वन्तरं वसुन्धरे. गीताया श्लोकदशकं सप्तपञ्चचतुष्टयं द्वौ त्रीनेकं तदर्थं वा श्लोकानायः पठेन्नरः. समापयामः. ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते. ओम शांति शांति शांतिः. धन्यवादः सर्वेभ्यः. पुनर्मिलामः. राम राम राम. धन्यवादः. धन्यवादः भगिनी.